श्री राधे प्रिय दर्शकों, स्वागत है आपका हमारे YouTube चैनल पर। आज हम जानेंगे कि पितृदोष से निवारण पाने के लिए एवं अपने पितरों को प्रसन्न करने के लिए एवं उनकी भक्ति प्राप्त करने के लिए एवं उनकी कृपा प्राप्त करने के लिए यह श्री पितृ मंत्र, जिसे नित्य सुनने से आपके जीवन के सभी कष्ट दूर होते हैं तथा आपके ऊपर से पितृदोष का निवारण होता है। तथा इस मंत्र के द्वारा अपने पितरों का आवाहन करें एवं पूजा करें नित्य प्रातःकालीन एवं उनको जल दें। आइए प्रारंभ करते हैं। ओम श्री पितृभ्यः नमः। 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 ओम
श्रीपितृभ्यः नमः। ॐ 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 श्रीपितृभ्यः
श्रीपितृभ्यः नमः। ॐ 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 श्रीपितृभ्यः नमः। ॐ
श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ
श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ
श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः नमः। ॐ श्रीपितृभ्यः
पितृभ्यः नमः। ॐ श्री पितृभ्यः नमः।